నమో వెంకటేశాయ. ఓం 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 నమో వెంకటేశాయ.
Om Namo Venkatesaya. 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 Om Namo Ve
వెంకటేశాయ. ఓం నమో వెంకటేశాయ. ఓం నమో వెంకటేశాయ. ఓం నమో
నమో వెంకటేశాయ. నమో వెంకటేశాయ. నమో ఓం శన్నో మిత్రశ్యం వరుణః శన్నో భవత్వర్యమా శన్న ఇంద్రో బృహస్పతిః శన్నో విష్ణురుక్రమః. నమో బ్రహ్మణే నమస్తే వాయో త్వమేవ ప్రత్యక్షం బ్రహ్మాసి త్వమేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి ఋతం వదిష్యామి సత్యం వదిష్యామి తన్మామవతు తద్వక్తారమవతు అవతు మాం అవతు వక్తారం. ఓం శాంతి శాంతి శాంతిః. శీక్షాం వ్యాఖ్యాస్యామః వర్ణస్వరః మాత్రాబలం సామసంధానః ఇత్యుక్తః శీక్షాధ్యాయః. సహ నౌ యశః సహ నౌ బ్రహ్మవర్చసం అథాతः సగోహితాయ ఉపనిషదం వ్యాఖ్యాస్యామః. పంచస్వధికరణేషు అధిలోకమధిజ్యోతిషమధివిద్యమధిప్రజమధ్యాత్మం తామహాసగోహితా ఇత్యాచక్షతే. అథాధిలోకం పృథివీ పూర్వరూపం ద్యౌరుత్తరరూపం ఆకాశసంధిః వాయుః సంధానం ఇత్యధిలోకం. అథాధిజ్యోతిషం అగ్నిః పూర్వరూపం ఆదిత్య ఉత్తరరూపం ఆపః సంధిః వైద్యుతః సంధానం ఇత్యధిజ్యోతిషం. అథాధివిద్యం ఆచార్యః పూర్వరూపం అంతేవాస్యుత్తరరూపం విద్యాసంధిః ప్రవచనగో సంధానం ఇత్యధివిద్యం. అథాధిప్రజం మాతా పూర్వరూపం పితోత్తరరూపం ప్రజాసంధిః ప్రజననగో సంధానం ఇత్యధిప్రజం. అథాధ్యాత్మం అధరాహనుః పూర్వరూపం ఉత్తరాహనురుత్తరరూపం వాక్సంధిః జిహ్వాసంధానం ఇత్యధ్యాత్మం. ఇమా మహాసగోహితాః య ఏవమేతా మహాసగోహితా వ్యాఖ్యాతా వేద సంధీయతే ప్రజయా పశుభిః బ్రహ్మవర్చసేనాన్నాద్యేన సువర్గేణ లోకేన యశ్ఛందసామృషభో విశ్వరూపః ఛందోభ్యోऽధ్యమృతాత్ సంబభూవ సమేంద్రో మేధయా స్పృణోతు అమృతస్య దేవధారణో భూయాసం శరీరం మే విచర్షణం జిహ్వా మే మధుమత్తమా కర్ణాభ్యాం భూరి విశ్రువం బ్రహ్మణః కోశోऽసి మేధయా పిహితః श्रुतं मे गोपाय आवहन्ति वितन्वाना कुर्वाणा चीरमात्मनः वासागोऽसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावह लोमशां पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोजने सानि स्वाहा श्रेयानुवस्य सोऽसानि स्वाहा तन्त्वाभग प्रविशानि स्वाहा समाभग प्रविश स्वाहा तस्मिन् सहस्रशाखे निभगाहं द्वयि मृजे स्वाहा यथा प्रवतायन्ति यथा मासाहर्जरम् एवं मां ब्रह्मचारिणः भ्रातरायन्तु सर्वतः स्वाहा प्रतिवेशोऽसि प्रमाभाहि प्रमापद्यस्व भूर्भुवः स्वविधि वा एतास्तिस्रो व्याहृदयः तासामहस्मैतां चतुर्थीम् माहाचमस्य प्रवेशयते मह इति तद्ब्रह्म स आत्मा अङ्गान्यन्या देवताः भूरिति वा अयं लोकः भुव इत्यन्तरिक्षम् सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः
मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिकोटिमहीयन्ते भूरिति वारुचः भुव इति सामादि सुवरिति यजुर्गोषे मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृदयः तायो वेद स वेद ब्रह्म सर्वेऽस्मै देवा बलिमावहन्ति स य एषोऽन्तर्हृदय आकाशः तस्मिन्नयम् पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके एषस्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते यतो ह्यशीर्षकभागे भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरम् ब्रह्म सत्यात्मप्राणारामम् मनहानन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्म पृथिव्यन्तरिक्षम् द्यौर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि अपरोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मम् प्राणो व्यानो पान उदानः समानः चक्षुश्रोत्रम् मनो वाक्त्वग् चर्मभागो सद्गस्नावास्थिमज्जा एतदधिविधाय ऋषिरवोचुत् पान्तम् वा इदगो सर्वम् पान्तेनैव पान्तग्स्पृणोतीति ओमिति ब्रह्म ओमितीरगो सर्वम् ओमित्येतदनुगुणः स्मराप्याश्रावयेत्याश्रावयन्ति ओमिति सामादिगायन्ति ओमिति शस्त्राणि शगोसन्ति ओमित्यध्वर्युः प्रतिकरम् प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्रवाणीति ब्रह्मैवोपाप्नोति अगञ्ज स्वाध्याय प्रवचने च सत्यम् च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च दमश्च स्वाध्याय प्रवचने च शमश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रम् च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषम् च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजादिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तथैरितपाणित्यः पौरुषिष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धितपस्तद्धितपः अहम् वृक्षस्य रेरिव कीर्तिः पृष्ठम् गिरेरिव ऊर्ध्वपवित्रो वाजिनीव स्वमृतमस्मि द्रविणकोसमर्चसम् सुमेधामृतोक्षितः इति त्रिशङ्गोर्वेदानुवचनम् वेदमनोच्चाचार्योऽन्तेवासिनमनुषास्ति सत्यम् वद धर्मम् चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियम् धनमाहृत्य प्रजातन्तुम् मा व्यवच्छेत्सीः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमदितव्यम् कुशलान्न प्रमदितव्यम् भूत्यैन प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमदितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव ध्यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि नो इतराणि एकेतास्मच्छ्रेयागुंसो ब्राह्मणाः तेषाम् त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् धिया देयम् संविदा देयम् अथ यदि ते कर्म विधिकित्सा वा वृत्तविधिकित्सा वा स्यात्
ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु ये तत्र ब्राह्मणाः सम्मर्षिणः युक्ताः अलोक्षा धर्मकामाः स्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्यम् शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् रतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत् आवीन्माम् आवीद्वक्तारम् ॐ शान्तिः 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 ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यम् ज्ञानमनन्तम् ब्रह्म यो वेदनिहितम् गुहायाम् परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विभश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः स वा एष पुरुषोऽन्नरसमयः तस्येदमेव शिरः अयम् दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदम् पुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते याः काश्च पृथिवीकश्रिताः अथो अन्नेनैव जीवन्ति अथैनरभियन्त्यम् ततः अन्नगो हि भूतानाम् ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वम् वै तेन्नमाप्नुवन्ति येन ब्रह्मोपासते अन्नगो हि भूतानाम् ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते जातान्यन्नेन वर्धन्ते अद्यतेऽत्ति च भूतानि तस्मादन्नन्तरुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योऽन्तरात्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति प्राणम् देवानुप्राणन्ति मनुष्याः पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव तायुर्यन्ति ये प्राणम् ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् अन्योऽन्तर आत्मा मनोमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः आवेश आत्मा अथर्वाङ्गिरसः पुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दम् ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्योऽन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य श्रद्धैव शिरः ऋतम् दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महः पुच्छम् प्रतिष्ठा तदप्ये
श्लोको भवति विद्यामै यज्ञम् तनुते कर्माणि तनुते विज्ञानम् देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानम् ब्रह्मचेद्वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्माद्विज्ञानमयात् अन्योऽन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयम् पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो न प्रश्नाः उदा विद्वानमुल्लोकम् प्रेत्य कश्चन गच्छति आहो विद्वानमुल्लोकम् प्रेत्य कश्चित् समश्नुता सोकामयता बहुस्याम् प्रजायेति सतपोदप्यता सतपस्तत्वा इदगो सर्वमसृज यदिदम् किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यत्यभवत् निरुक्तम् च निरुक्तम् च निलयनम् च निलयनम् च विज्ञानम् च विज्ञानम् च सत्यम् च नृतम् च सत्यमभवत् यदिदम् किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै सदजायत तदात्मानज्ञः स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत हि यद्वै तत्सुकृतम् रसो वै सः रसगृह्येवायल्लब्ध्वानन्दी भवति को ह्येवान्यात् कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदा ह्येवैष एतस्मिन्न दृश्येनात्ये निरुक्ते योजने भयम् प्रतिष्ठाम् विन्दते अथसो भयम् गतो भवति यदा ह्येवैष एतस्मिन्नुदरमन्तरम् कुरुते अथ तस्य भयम् भवति तत्त्वेव भयम् विदुषो मन्वानः स्यात् तदप्येष श्लोको भवति भीषास्माद्वारः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य नीमागोषा भवति युवा स्यात् साधु युवाध्यायकः आशिष्ठो दुरिष्ठो बलिष्ठः तस्येयम् पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतम् मानुष आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतम् मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतम् देवगन्धर्वाणामानन्दाः स एकः पितॄणाम् चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतम् पितॄणाम् चिरलोकलोकानामानन्दाः स एक आजानजानान् देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमाजानजानान् देवानामानन्दाः स एकः कर्मदेवानाम् देवानामानन्दः ये कर्मणा देवानपि हन्ति श्रोत्रियस्य च कामः तस्य ते ये शतम् कर्मदेवानाम् देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतम् देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतम् बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः श्रोत्रियस्य च कामः तस्य ते ये शतम् प्रजापतेरानन्दाः स एको ब्रह्मणानन्दः श्रोत्रियस्य
यस्य च कामः तस्य स यश्चायम् पुरुषे यश्चासावादित्ये स एकः स य एवंवित् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतम् प्राणमयमात्मानमुपसङ्क्रामति एतम् मनोमयमात्मानमुपसङ्क्रामति एतम् विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दम् ब्रह्मणो विद्वान् न विभेति कुतश्च नेति एतगोहवावनतपति किमहनो साधुना करवम् किमहम् पापमकरवमिति स य एवम् विद्वानेति आत्मानज्ञस्पृणुते उभे ह्येवैषयेति आत्मानज्ञस्पृणुते य एवम् वेद इत्युपनिषत् भूर्वैवारुणिः वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तस्मा एतत् प्रोवाच अन्नम् प्राणम् चक्षुश्रोत्रम् मनोवाचमिति तनोहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयन्त्यभिसंविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति तदपोरप्यय सतमस्तत्त्वा अन्नम् ब्रह्मेति व्यजानात् अन्नाद्येव खल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नम् प्रयन्त्यभिसंविशन्ति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तमोहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोरप्यय सतपस्तत्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव खल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणम् प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तमोहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोरप्यय सतपस्तत्त्वा मनो ब्रह्मेति व्यजानात् मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तमोहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोरप्यय सतपस्तत्त्वा विज्ञानम् ब्रह्मेति व्यजानात् विज्ञानाद्येव खल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानम् प्रयन्त्यभिसंविशन्तीति तद्विज्ञाय पुनरेव वरुणम् पितरमुपससार अधीहि भगवो ब्रह्मेति तमोहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोरप्यय सतपस्तत्त्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दम् प्रयन्त्यभिसंविशन्तीति सैषा भार्गवी वारुणी विद्या परमे व्योमन् प्रतिष्ठिता य एवम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नन्नलिन्यात् तद्व्रतम् प्राणो वान्नम् शरीरमन्नादम् प्राणे शरीरम् प्रतिष्ठितम् शरीरे प्राणः प्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या
अन्नन्न परिचक्षीत तद्व्रतम् आपो वा अन्नम् ज्योतिरन्नादम् अप्सु ज्योतिः प्रतिष्ठितम् ज्योतिष्यावः प्रतिष्ठिताः तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नम् बहुकुर्वीत तद्व्रतम् पृथिवी वा अन्नम् आकाशोऽन्नादः पृथिव्यामाकाशः प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितम् स य एतदन्नमन्ये प्रतिष्ठितम् वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चनवसतो प्रत्याजक्षीत तद्व्रतम् तस्माद्यया च विधया बह्वन्नम् प्राप्नुयात् आराध्यस्मान्नमित्याजक्षते एतद्वै मुखतो नगोरार्धम् मुखतोऽस्मान्नगोराध्यते एतद्वै मध्यतो नगोरार्धम् मध्यतोऽस्मान्नगोराध्यते एतद्वा अन्ततो नगोरार्धम् अन्ततोऽस्मान्नगोराध्यते य एवम् वेद क्षेम इति वाचि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति पायौ इति मानुषीः समाज्ञाः अथ दैवीः तृप्तिरिति दृष्टौ बलमिति विद्युति यश इति पशुषु ज्योतिरिति नक्षत्रेषु प्रजातिरमृतमानन्द इत्युपस्थे सर्वमित्याकाशे तत्प्रतिष्ठेत्युपासीत प्रतिष्ठावान् भवति तन्मह इत्युपासीत महान् भवति तन्मम इत्युपासीत मानवान् भवति तन्नम इत्युपासीत नम्यन्ते स्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मणः परिमल इत्युपासीत पर्येणम् म्रियन्ते द्विषन्तः सपत्नाः पर्ये प्रिया भ्रातृव्याः स यश्चायम् पुरुषे यशसावादित्ये स एकः स य एवम् विद् अस्माल्लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रम्य एतम् प्राणमयमात्मानमुपसङ्क्रम्य एतम् मनोमयमात्मानमुपसङ्क्रम्य एतम् विज्ञानमयमात्मानमुपसङ्क्रम्य एतमानन्दमयमात्मानमुपसङ्क्रम्य इमान् लोकान् कामान्नीकामरूप्यनुसञ्चरन् एतत्सामगायन्नास्ते हा अहग्श्लोककृदहग्श्लोककृदहग्श्लोककृद अहमस्मि प्रथमजारुतास्य पूर्वम् देवेभ्यो अमृतस्य न भायि यो मा ददाति स इदेव मा वाह अहमन्नमन्नमदन्तमाग्नि अहम् विश्वम्भुवनमभ्यभवाम् सुवर्णज्योति य एवम् वेद इत्युपनिषत्
तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवागुंसः समिन्धते विष्णोर्यत्परमं पदम् पर्यात्य अनन्तरायाय सर्वस्तोमोऽधिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जयति आयङ्गोः पृश्नीरक्रमेत सादन्मातरम् पुरः पितरम् च प्रयन् स्वाहा अन्तश्चारति रोचनास्य प्राणादापानति व्याख्यन्महिषो दिवम् त्रिंशद्धाम विराजति वाक्पातङ्गायाधीयते प्रतिवस्तोरहद्युभिः ऋतम् च सत्यम् चाभिद्धात्तपसोऽध्याजायत ततो रात्र्याजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो आजायत अहोरात्राणि विदधद्विश्वस्य मिषतो वशी सूर्याचन्द्रमसौ धाता यथा पूर्वमाकल्पयत् दिवम् च पृथिवीम् चान्तरिक्षमथो स्वाहा संसमित्यो वसे वृषन्नग्ने विश्वान्यर्य इळस्पदे समिध्यसे स नो वसोऽन्याभार सङ्गच्छध्वम् संवादध्वम् संवो मनांसि जानताम् देवाभागै यथा पूर्वे सञ्जानाना उपासते समानो मन्त्रः समीतिः समानि समानम् मनः सह चित्तमेधा समानम् मन्त्रमभिमन्त्रयेव समानेन वो हविषा जुहोमि समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासादि तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपादये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वङ्गी गातु भेषजं छन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमो यवो विद्यायाग्रताः अन्यदेवाहुर्विद्ययान्यदाहुरविद्यया इति शुश्रुमधीरानायेनस्तद्वीचचक्षिरे विद्याञ्च विद्याञ्च यस्तद्वेदोभयज्ञसः अविद्यया मृत्युम् तीर्त्वा विद्ययामृतामश्नुते अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते ततो भूय इव ते तमो यवु सम्भूत्याग्रताः अन्यदेवाहुः सम्भवादन्यदाहुरसम्भवात् इति शुश्रुमधीरानायेनस्तद्वीचचक्षिरे सम्भूतिम् च विनाशम् च यस्तद्वेदोभयज्ञसः विनाशेन मृत्युम् तीर्त्वा सम्भूत्यामृतामश्नुते हिरण्मयेन पात्रेण सद्यस्यापीहितम् मुखम् तत्त्वम् पूषन्नपावृणु सत्यधर्माय दृष्टये पूषन्नेकर्षेयमसूर्यप्राजापत्यव्यूहरश्मीन् समोहतेजो यत्ते रूपम् कल्याणतमन्तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनीलममृतमथेदम् भस्मान्तग्गुं शरीरम् ॐ क्रतोस्मर कृतज्ञस्मर क्रतोस्मर कृतज्ञस्मर अग्नेनया सुपथाराये अस्मान् विश्वानि देवमयुनानि विद्वान्
युयोध्यस्मज्जोहुराणमेनो भूयिष्ठान् तेन मा उक्तिम् विधेम ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः समुद्र उदरमन्तरिक्षम् वायुर्द्यावा पृथिवी आण्डौग्रावाशे भस्सो मोरेतो यज्ञभ्यते तद्विद्योतते यद्विधूनुते तत्स्तनयति यन्मेहति तद्वर्षति वागे वास्य वागहर्वा अश्वस्य जायमानस्य महिमा पुरस्ताज्जायते रात्रिरेरम् महिमा पश्चादनुजायत एतौ वै महिमानामश्वमभितः बभूव दुर्हयो देवानवहदर्वासुरानुवाजी गन्धर्वानश्वो मनुष्यान् समुद्रो वाश्वस्य योनिः समुद्रो बन्धुः यद्दर्शपूर्णमासौ यजते अश्वस्यैव मेभ्यस्य पदे पदे जुहोति एतदनुगुरिः स्म वै पुरा अश्वस्य मेभ्यस्य पदे पदे जुह्वति यो वा अश्वस्य मेभ्यस्य विवर्तनम् वेद अश्वस्यैव मेभ्यस्य विवर्तने जुहोति असौ वा आदित्योऽश्वः सदाहवनीयमागच्छति तद्विवर्तते यदग्निहोत्रम् जुहोति अश्वस्यैव मेभ्यस्य विवर्तने जुहोति एतदनुकृतिः स्म वै पुरा अश्वस्य मेभ्यस्य विवर्तने जुह्वति यदेकादशेहन् प्रवृज्यते इन्द्रो भूत्वा त्रिष्टुभमेति यद्वादशेहन् प्रवृज्यते सोमो भूत्वा सुत्यामेति यत्पुरस्तादुपसदान् प्रवृज्यते तस्मादितः परागमोल्लोकादस्तपन्नेति यदुपरिष्टादुपसदाम् प्रवृज्यते तस्मादमुदोर्वागिमान् लोकादस्तपन्नेति य एवम् वेद ऐव तपति तस्यैवात्मा पदवित्तम् विदित्वा न कर्मणा लिप्यते पापकेन पञ्चपञ्चाशतस्त्रिवृतः संवत्सराः पञ्चपञ्चाशतः पञ्चदशाः पञ्चपञ्चाशतः सप्तदशाः पञ्चपञ्चाशत एकविंशाः विश्वसृजागो सहस्रसंवत्सरम् एतेन वै विश्वसृज इदम् विश्वमसृजन्त यद्विश्वमसृजन्त तस्माद्विश्वसृजः विश्वमेनाननुप्रजायते ब्रह्मणः सायुज्यगोसलोकतायन्ति एतासामेव देवतानागुम् सायुज्यम् साष्टितागौ समानलोकतायन्ति य एतदुपयन्ति ये चैनत्प्राहुः येभ्यश्चैनत्प्राहुः ॐ तस्यैवम् विदुषो यज्ञस्यात्मा यजमानः श्रद्धापत्रे शरीरमिध्वमुलो वेदर्लोमानि बर्हिर्वेदः शिखा हृदययोपः काम आज्यम् मन्युः पजुस्तवोऽग्निः शमयिता दक्षिणा वाग्भूता प्राण उद्गाता चक्षुरद्धरयुर्मनो ब्रह्मा श्रोत्रमग्नेयावध्रियते सा दीक्षाय दश्नाति यत्पिबति तदस्य सोमपानै यद्रमते तदुपसदो यत्सञ्चरत्युपविशत्युत्तिष्ठते च सप्रवर्ग्यो यन्मुखम् तदा हवनीयो यदस्य विज्ञानम् दज्जुहोति यत्सायम् प्रातरत्ति तत्समिधो यत्सायम् प्रातर्मध्यम् विरञ्जतानि सवनानि ये अहोरात्रे ते दर्शपूर्णमासौ येऽर्धमासाश्च ते चातुर्मास्यानि यर्तवस्ते पशुबन्धाये संवत्सराश्च ते हर्गणाः सर्ववेदसंवा एतत्
तत्सत्रय्यन्मरणम् तदवभृथ एतद्वै जरावर्यवग्निहोत्रको सत्रय्य एवम् विद्वानुदगयने प्रमीयते देवानामेव महिमानम् गत्वा युज्यस्य सायुज्यम् गच्छत्यथयो दक्षिणे प्रमीयते पितॄणामेव महिमानम् गत्वा चन्द्रमसः सायुज्यम् सत्येतो सूर्या चन्द्रमसोर्महिमानो ब्राह्मणो विद्वानभिदयति तस्मात् ब्रह्मणो महिमानमाप्नोति तस्मात् ब्रह्मणो महिमानमित्युपनिषत् ॐ येषस्य धारया सुधा
तत्सवितुर्वरेण्यो भार्गो देवस्य धीमहि धियो यो न ब्रह्मा प्रजापतिर्वाच प्रजापतिर्मनवे मनुप्रजाभ्यः आचार्यकुलात् वेदमधीत्य यदा विधानं गुरोर्कर्मादिशेषेण अभिसमावित्य कुटुम्बे सुचौदेशे स्वाध्यायमधीयानः धार्मिकान् विदधत् आत्मनि सर्वेन्द्रियाणि सम्प्रतिष्ठाप्य अहिंसन् सर्वभूतान्यन्यत्रेभ्यः सकल्वेवं वर्तयन् यावदायुषं ब्रह्मलोकमभिसम्पद्यते न च पुनरावर्तते न च पुनरावर्तते ओमाप्यायन्नमहाङ्गानि वाक्प्राणचक्षुश्रोत्रम् अथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं मामा ब्रह्म निराकरोत् अनिराकरणमस्तु निराकरणं मे अस्तु तदात्मनि निरते उपनिषत्सु धर्माः ते मयि सन्तु शान्ताद्यौ शान्ता पृथिवी शान्तमिदमुर्वा अन्तरिक्षम् शान्तं भूतं च भव्यं च सर्वमेव शमस्तु नः यय्यापारमेष्ठिनी वाग्देवी ब्रह्मा संशिता ययैव सा सृजे घोरं तयैव शान्तिरस्तु नः पृथिवी शान्तिरन्तरिक्षं शान्तिर्द्यौ शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे मे देवाः शान्तिः सर्वे मे देवाः शान्तिः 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 शान्तिभिः ताभिः शान्तिभिः सर्वशान्तिभिः शमायामोऽहम् यदिह घोरं यदिह क्रूरं यदिह पापं दच्छान्तं तच्छिवं सर्वमेव शमस्तु नः ॐ प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारमकार इति तारे तथा समभरत्तदेतदोमिति यमुक्त्वामुच्यते योगी जन्म संसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनलोकं गमिष्यति तदिदम्बरं पुण्डरीकं विज्ञानघनम् तस्मात् तदिदावन्मात्रम् ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनो सर्वभूतस्थमेकं नारायणम् कारणरूपमकारपरब्रह्मो एतत्सर्वधिरो योधीते प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायमधीयानो दिवसकृतं पापन्नाशयति माध्यन्तरमादित्याभिमुखो धीयानः पञ्चपादक उपपादकात् प्रमुच्यते सर्ववेदपारायण पुण्यं लभते नारायण सायुज्यमवाप्नोति नारायण सायुज्यमवाप्नोति एवं वेद इत्युपनिषत् आभिर्गीर्भिर्यदतो